भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने कुछ विरोधार्थक शब्दों का अभ्यास किया। इस पाठ के आरंभ में हम उनका और भी अभ्यास करके कुछ नए विरोधार्थक शब्द भी जानेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे पुरातनं, नूतनं, बहु, किंचित्, दीर्घः, ह्रस्वः इत्यादि शब्दान् ज्ञातवन्तः। तेषां बिन्दूनां पुनः स्मारणं किंचित् कुर्मः। भीमः बहु खादति। अहं किंचित् कार्यं करोमि। बहु खादामि, किंचित् कार्यं करोमि। गंगा नदी दीर्घा अस्ति। रंगराव मार्गः ह्रस्वः अस्ति। मम घटी पुरातन घटी। मम युतकं नूतन युतकम्। भवन्तः वदन्ति वा? भवती वदतु। मम वस्त्रं नूतन वस्त्रं। मम घटी नूतन घटी। मम घटी नूतन घटी। मम घटी नूतन घटी। मम वेणी ह्रस्वा वेणी। उत्तमम्। मम उपनेत्रं पुरातन उपनेत्रम्। उत्तमम्। अहं बहु कोलाहलं करोमि। मम गृहं नूतन गृहम्। अहं बहु चाकलेहान् पातयामि। नवदेहली मार्गे दीर्घः अस्ति। नवदेहल्यां मार्गः दीर्घः अस्ति। नवदेहल्यां मार्गः दीर्घः अस्ति। मम लेखनी पुरातन लेखनी। मम वेणी दीर्घः अस्ति। मम वेणी दीर्घा अस्ति। मम वेणी दीर्घा अस्ति। मम उत्तरीयं दीर्घः अस्ति। मम उत्तरीयं दीर्घम् अस्ति। मम उत्तरीयं दीर्घम् अस्ति। मम स्यूतः पुरातनस्यूतः। सः बहु खादति। अहं किञ्चित् जानामि। पुनः वदतु। अहं किञ्चित् जानामि। अहं बहु जानामि, किञ्चित् वदामि। उत्तमम्। अहं बहु मोदकं खादामि। देहली नगरे पुरातन भवनम् अस्ति। मम पाठशाला नूतन पाठशाला। मम पाठशाला नूतन पाठशाला। पाठशाला नूतन पाठशाला। एषः वृक्षः उन्नतः अस्ति। एषः वृक्षः उन्नतः अस्ति। एषः वृक्षः वामनः अस्ति। वृक्षः कथमस्ति? वृक्षः उन्नतः अस्ति। वृक्षः कथमस्ति? वृक्षः वामनः अस्ति। पुरुषः कथमस्ति? पुरुषः उन्नतः अस्ति। पुरुषः कथमस्ति? पुरुषः वामनः अस्ति। अभिजितः उन्नतः अस्ति। सूरजः वामनः अस्ति। कः उन्नतः अस्ति? अभिजितः उन्नतः अस्ति। कः वामनः अस्ति? सूरजः वामनः अस्ति। इन शब्दों का अर्थ विवरण करने की तो कोई जरूरत नहीं है ना? इदानीं वर्णवाचकानां परिचयं सम्पादयामः। शुकः। शुकस्य वर्णः हरितः। शुकस्य वर्णः कः? शुकस्य वर्णः हरितः। पर्णं। पर्णस्य वर्णः कः? पर्णस्य वर्णः हरितः। पुष्पस्य वर्णः पीतः। पुष्पस्य वर्णः कः? पुष्पस्य वर्णः पीतः। सेमन्ती पुष्पम्। सेमन्ती पुष्पस्य वर्णः कः? सेमन्ती पुष्पस्य वर्णः पीतः। काकस्य वर्णः कृष्णः। काकस्य वर्णः कः? काकस्य वर्णः कृष्णः। कृष्णफलकस्य वर्णः कः? कृष्णफलकस्य वर्णः कृष्णः। पत्रस्य वर्णः श्वेतः। पत्रस्य वर्णः कः? पत्रस्य वर्णः श्वेतः।
दन्तस्य वर्णः कः? दन्तस्य वर्णः श्वेतः। क्षीरस्य वर्णः कः? क्षीरस्य वर्णः श्वेतः। आसन्दस्य वर्णः रक्तः। आसन्दस्य वर्णः कः? आसन्दस्य वर्णः रक्तः। स्वादुफलम्। स्वादुफलस्य वर्णः कः? स्वादुफलस्य वर्णः रक्तः। अन्तः रक्तम् अस्ति। रक्तस्य वर्णः कः? रक्तस्य वर्णः रक्तः। उत्तिष्ठतु। वस्त्रस्य वर्णः नीलः। वस्त्रस्य वर्णः कः? वस्त्रस्य वर्णः नीलः। भित्तेः वर्णः कः? भित्तेः वर्णः नीलः। आकाशस्य वर्णः कः? आकाशस्य वर्णः नीलः। उत्तमम्। राष्ट्रध्वजः। राष्ट्रध्वजे त्रयः वर्णाः सन्ति। कः वर्णः? हरितः वर्णः। कः वर्णः? श्वेतः वर्णः। काषायः वर्णः। कः वर्णः? काषायः वर्णः। चक्रम् अस्ति। चक्रस्य वर्णः कः? चक्रस्य वर्णः नीलः। कः कः वर्णः अस्ति? हरितः, श्वेतः, काषायः, नीलः। ओ, चक्रस्य वर्णः कः? चक्रस्य वर्णः नीलः। राष्ट्रध्वजे कः कः वर्णः अस्ति? राष्ट्रध्वजे हरितः, श्वेतः, काषायः, नीलः वर्णः अस्ति। उत्तमम्। कस्य कः वर्णः इति इदानीं वदन्तु। मेघस्य वर्णः नीलः। उत्तमम्। पर्णस्य वर्णः हरितः। उत्तमम्। केशस्य वर्णः कृष्णः। उत्तमम्। हंसस्य वर्णः श्वेतः। नीलकण्ठस्य कण्ठः नीलः। क्षीरस्य वर्णः श्वेतः। श्रीकृष्णस्य वर्णः नीलः। रंगों के नाम संस्कृत में कैसे बताने हैं यह तो आप जान ही गए होंगे। इन वर्णवाचक शब्दों की विशेषता यह है कि यह सभी शब्द पुल्लिंगी होते हैं, जैसे श्वेतः, पीतः, कृष्णः, नीलः, रक्तः, काषायः, हरितः आदि। अहम् ईदृशफलम् इच्छामि, तादृशफलं न इच्छामि। मम समीपे ईदृशघटी अस्ति। हस्तम् उपरि करोतु। तादृशघटी नास्ति। मम समीपे तादृशघटी नास्ति। भवत्याः समीपे कीदृशघटी अस्ति? मम समीपे ईदृशघटी अस्ति। भवतः समीपे ईदृशघटी अस्ति वा? मम समीपे तादृशघटी नास्ति। उत्तमम्। मम गृहे ईदृशकपिः अस्ति। कस्यापि गृहे ईदृशकपिः अस्ति वा? मम गृहे अपि तादृशकपिः अस्ति। भवत्याः गृहस्य कपिः ईदृशशब्दं करोति वा? मम भवत्याः गृहस्य कपिः ईदृशशब्दं करोति वा? तादृशशब्दं करोति। ओ महामर्कटः। इदानीम् अहं वस्तु प्रदर्श्य भिन्न भिन्न नाम वदामि। तादृशवस्तु भवतां गृहे अस्ति वा नास्ति वा इति वदन्तु। दण्डः। मम गृहे तादृशदण्डः नास्ति। उत्तमम्। अस्ति वा नास्ति वा? नास्ति। पुनः वदतु। मम गृहे तादृशदण्डः नास्ति। घटी। मम गृहे अपि तादृशघटी अस्ति। चषकः। मम गृहे अपि तादृशचषकः अस्ति। लेखनी। मम गृहे तादृशलेखनी अस्ति। पाञ्चालिका। मम गृहे तादृशपाञ्चालिका नास्ति। आसन्दः।
मम गृहे तादृशः सङ्घः अस्ति। उत्तमम्। कपिः। मम गृहे तादृश कपिः नास्ति। कृष्णफलकम्। मम गृहे तादृश कृष्णफलकः नास्ति। युतकम्। मम समीपे तादृशयुतकं नास्ति। करवस्त्रम्। मम समीपे तस्य करवस्त्रं नास्ति। ईदृशकरवस्त्रम् अस्ति वा? मम समीपे तादृशकरवस्त्रं नास्ति। उत्तमम् उत्तमम्। भवतः समीपे कीदृशवस्त्रम् अस्ति? मम समीपे कीदृशवस्त्रम् अस्ति। कीदृशवस्त्रम् अस्ति? ईदृशवस्त्रम् अस्ति। मम समीपे ईदृशवस्त्रम् अस्ति। मम समीपे ईदृशवस्त्रम् अस्ति। मम समीपे ईदृशघटी अस्ति। मम समीपे ईदृशघटी अस्ति। मम समीपे ईदृशयुतकम् अस्ति। मम समीपे ईदृश उत्तरीयम् अस्ति। उत्तमम्। मम समीपे ईदृशं वस्त्रम् अस्ति। उत्तमम्। मम समीपे ईदृश उपनेत्रम् अस्ति। ईदृशकङ्कणं कस्यापि समीपे नास्ति। मम समीपे ईदृशकङ्कणम् अस्ति। ईदृशपत्रं कुत्र लभ्यते? तादृशपत्रम् अक्षरे लभ्यते। मम समीपे ईदृशकरवस्त्रम् अस्ति। ईदृशवस्त्रं कस्यापि समीपं नास्ति। ईदृशकर्णकुण्डलम् अस्याः समीपे नास्ति। कस्यापि समीपे नास्ति। पुनः वदतु। ईदृशकर्णकुण्डलं कस्याः समीपे नास्ति। कस्याः अपि समीपे नास्ति। पुनः वदतु। ईदृशकर्णकुण्डलं कस्याः अपि नास्ति। कस्यापि समीपे नास्ति। मम समीपे ईदृशयुतकम् अस्ति। उत्तमम्। ईदृश, तादृश, कीदृश। इस तरह का, उस तरह का, किस तरह का, इस अर्थ में इन 3 शब्दों का प्रयोग किया जाता है। इदानीम् एकं नूतनम् अंशं जानीमः। संदीपः क्रीडांगणं गच्छति, क्रीडति। संदीपः क्रीडितुं क्रीडांगणं गच्छति। संदीपः क्रीडितुं क्रीडांगणं गच्छति। संदीपः किमर्थं क्रीडांगणं गच्छति? संदीपः क्रीडितुं क्रीडांगणं गच्छति। उत्तमम्। बालकः विद्यालयं गच्छति, पठति। बालकः पठितुं विद्यालयं गच्छति। बालकः किमर्थं विद्यालयं गच्छति? बालकः पठितुं विद्यालयं गच्छति। उत्तमं। पठति, पठितुं। क्रीडति, क्रीडितुं। खादति, खादितुं। जानाति, ज्ञातुं। वदति, वक्तुं। पिबति, पातुं। पिबति, पातुं। पिबति, पातुं। गच्छति, गन्तुं। आगच्छति, आगन्तुम्। उत्तिष्ठति, उत्थातुं। उत्थातुम्। उत्तिष्ठति, उत्थातुम्। उपविशति, उपातुम्। उपवेष्टुम्। उपविशति, उपवेष्टुं। जानाति, ज्ञातुं। करोति, कर्तुं। कर्तुं। करोति, कर्तुं। शृणोति, श्रोतुं। शृणोति, श्रोतुं। वदति, वक्तुं। शृणोति, श्रोतुं। खादति, खादितुं। खादति, खादितुं। ददाति, दातुं। दातुं। ददाति, दातुं। पश्यति, दृष्टो। द्रष्टुं। पश्यति, द्रष्टुम्। इदानीम् अन्यविध अभ्यासं कुर्मः। अहम् एकं वाक्यं वदामि। यथा
बालकः विद्यालयं गच्छति। भवन्तः बालकः विद्यालयं गन्तुम् इच्छति इति वदन्तु। ज्ञातं वा? ज्ञातम्। रमेशः क्रिकेट् क्रीडति। रमेशः क्रिकेट् क्रीडितुम् इच्छति। राघवः पठति। राघवः पठितुम् इच्छति। मुकेशः वदति। मुकेशः वक्तुम् इच्छति। लता क्रीडति। लता क्रीडितुम् इच्छति। वेङ्कटेशः चालयति। वेङ्कटेशः चालयितुम् इच्छति। महेशः चलनचित्रं पश्यति। महेशः चलनचित्रं द्रष्टुम् इच्छति। षण्मुखः गृहे वासं करोति। षण्मुखः गृहे वासं कर्तुम् इच्छति। षण्मुखः गृहे वासं कर्तुम् इच्छति। वासुदेवः देहलीं गच्छति। वासुदेवः देहलीं गन्तुम् इच्छति। महिला आभरणं धरति। महिला आभरणं धरितुम् इच्छति। धर्तुम् इच्छति। महिला आभरणं धर्तुम् इच्छति। पुरुषः शक्तिं प्रदर्शयति। पुरुषः शक्तिं प्रदर्शयितुम् इच्छति। पंडितः कथां वदति। पंडितः कथां वक्तुम् इच्छति। वक्तुम् इच्छति। पंडितः पंडितः कथां वक्तुम् इच्छति। गायकः गीतं गायति। गायकः गानं गातुम् इच्छति। ये सब तुमुन प्रत्ययान्त रूप है, इसीलिए इन शब्दों के अंत में तुम ऐसे सुनाई देता है, जैसे गन्तुम, पठितुम, लेखितुम आदि। इदानीं वयम् एकं सुभाषितं शृणुमः। मातृवत्परदारेषु परद्रव्येषु लोष्टवत्। मातृवत्परदारेषु परद्रव्येषु लोष्टवत्। आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। मातृवत् परदारेषु परद्रव्येषु लोष्टवत्। आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। स पंडितः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। सर्वदा पंडितः उदारदृष्ट्या पश्यति। पंडितः इत्युक्ते सज्जनः। सज्जनः अन्य भगिनीः, अन्य महिलाः कथं पश्यति? अन्य भगिनीः सः मातरः इत्येव चिन्तयति, तया दृष्ट्या एव पश्यति। एवमेव बहूनां समीपे धनं भवति, सम्पत् भवति। सज्जनः कया दृष्ट्या पश्यति? सः तत् धनं, परेषां धनं मृत्तिकाम् इव पश्यति। तद्धनं मृत्तिका समाना इत्येव चिन्तयति। एवमेव प्राणिनः जीवन्ति प्रपञ्चे। प्राणिनां विषये सज्जनस्य व्यवहारः कथं भवति? यथा स्वस्य विषये मृदुतया श्रेष्ठतया व्यवहारं करोति, तथैव सर्वप्राणिभिः सह व्यवहारं करोति।
एवं पंडितस्य दृष्टिः सर्वदा विशाला भवति। तादृशः एव पंडितः इति उच्यते। सुभाषितस्य अर्थः ज्ञातः वा? दूसरों के स्त्रियों को माता के समान, दूसरे के धन को पत्थर के समान और सभी प्राणियों को अपने जैसा जो देखता है वही पंडित कहलाता है। अहम इदानीम् एकां कथां वदामि। एकः ग्रामः, ग्रामे एकः सत्पुरुषः, सः बहु सज्जनः। सः जीवनार्थं धनस्य संग्रहं न कृतवान्, भिक्षाटनवृत्त्या जीवनं करोति स्म। भिक्षाटनं करोति, जीवनं करोति, धनसंग्रहं न करोति। प्रतिदिनं तपः करोति, प्रातःकाले, मध्याह्ने, रात्रौ एवं तदा तदा तपः करोति। तपः करोति, मनसः संस्कारः भवति। तत्कारणतः तस्य मनः शुद्धं सात्विकम् अस्ति। एका शक्तिः आगता, तपसः प्रभावेण तस्य मनसः एका शक्तिः आगता। का सा शक्तिः? अन्यस्याः मनसि अथवा अन्यस्य मनसि यः भावः भवति, तं भावं सः सज्जनः ज्ञातुं शक्नोति। सः सत्पुरुषः तपसः प्रभावेण एव तत्सर्वं ज्ञातुं शक्नोति स्म। एकदा सः अन्यं ग्रामं गच्छति। सः ग्रामः दूरे अस्ति। मार्गे आयासः भवति। समीपे एकं कुटीरं पश्यति। तत्र गच्छति, स्वामिनं पृच्छति, कृपया किञ्चित् जलं ददातु। यजमानः आगच्छति, जलं ददाति। यदा किञ्चित् पिबति, तस्य मनसि किमपि भवति। सः चिन्तयति, जलं पर्याप्तं, गच्छामि इति त्वरां करोति। तदा गृहस्य स्वामी वदति, भोः न गच्छतु, किञ्चित् क्षीरं ददामि, क्षीरं स्वीकरोतु। परन्तु एषः सज्जनः वदति, नैव अहं गच्छामि। परन्तु गृहस्वामी बहु आग्रहं करोति। अन्तः गच्छति, क्षीरमानयति। बहु आग्रहकारणतः सः सज्जनः तिष्ठति, क्षीरं गृह्णाति। सज्जनः स्वीकृतवान् आग्रहकारणतः, परन्तु हस्तेन किञ्चिदेव क्षीरं पीतवान्। तदा एव तस्य मनसि एकविधस्पन्दनम् अभवत्। सः गृहस्वामिनं पृष्टवान्, भवतः गृहे धेनुः अस्ति वा? गृहस्वामी वदति, आम् अस्ति। पुनः सत्पुरुषः पृच्छति, एकवारं द्रष्टुम् इच्छामि। अस्तु आगच्छतु इति सत्पुरुषं गृहस्वामी नयति। सत्पुरुषः धेनुं पश्यति। धेनोः कण्ठे बन्धनमस्ति, बन्धनमपि पश्यति। धेनोः बहिर्गमन मार्गमपि पश्यति। तदा गृहस्वामी पृच्छति, किमर्थं भवान् तथा पश्यति? किमपि नास्ति इति सत्पुरुषः वदति। तदा पुनः एषः गृहस्वामी आग्रहं करोति, वदतु वदतु। अस्तु इति सत्यं वदति। एषा धेनुः भवदीया धेनुः न, कुतश्चित् चोरिता धेनुः, सत्यं वा न वा? तदा गृहस्वामिनः मुखं म्लानं भवति। सत्यं, परन्तु भवान् कथं ज्ञातवान् इति पृच्छति। तदा एषः वदति, सत्पुरुषः, भोः गृहस्वामिन्, भवान् क्षीरं दत्तवान्। तदा मम मनसि विकारः समुत्पन्नः। मम मनसि अपि अहं चोरयामि इति भावः उत्पन्नः। तदर्थम् अहं गोष्ठं गत्वा सर्वं दृष्टवान्। परन्तु यदा चौर्यं करणीयमेव इति महती इच्छा अभवत्, अहं गन्तुं त्वरां कृतवान्। एवम् आहारस्य प्रभावः मनसः उपरि भवति।
चोरः यदि आहारं ददाति मनुष्यस्य अपि चौर्यबुद्धिः भवति। एवमेव एतस्मिन् सन्दर्भे अभवत्। अहं चिन्तितवान् एषा धेनुः चोरिता धेनुः, तदर्थं मम मनसि अपि चौर्यं करणीयम् इति बुद्धिः उत्पन्ना। सत्यं वा न वा, एषा धेनुः चोरिता वा न वा? तदा गृहस्वामी स्वात्मनः दोषम् अङ्गीकरोति। सत्यम्, इतः परम् अहम् एतां धेनुं मम गृहे न स्थापयामि, एतस्य यजमानाय प्रत्यर्पयामि इति वदति, प्रत्यर्पयति च। कथायाः अर्थः ज्ञातः किल? धन्यवादः, नमो नमः।